भद्रम कर्णे शृणुयाम देवाम भद्रम पश्ये माक्षभिर्यत्राः स्थिरैरङ्गैः तुष्ट्वा गुंसस्तनोभिर्व्यशेमहि देवहितं जदायुः शतमिन् शरदोः अन्तिदेवां यत्र नश्य ग्राञ्जरसन्तनूनाम् पुत्रासो यत्र वितरोः भवन्ति मानो मध्यामृरिखतायुर्गन्तोः ऐतर्यौरैतिरन्तरिक्षमैतिर्मातां सविता स पुत्रः विश्वेदेवामैतिः पञ्चजनामैतिर्यातमैतिर्यनि त्वं मम द्यौः शान्तिः अन्तरिक्षगुंशान्तिः प्रथवे शान्तिरापः शान्तिभूषतयः शान्तिः वनस्पतयः शान्तिः विश्वे देवाः शान्तिः ब्रह्मशान्तिः सर्वगुंशान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि चन्द्रमां मनसो जातश्चक्षोः सूर्यो अजायतः श्रोत्रादायोश्च प्राणश्च मुखान्दग्निः रजायत अम्मिल्ली करा या पापा भी